स्वामिनः द्वारकापीठे पट्टाभिषिक्तान् कुर्मः। मन्त्रान् पठन्तु। ॐ सुरास्त्वामभिषिञ्चन्तु ये च सिद्धाः पुरातनाः ब्रह्मा विष्णुश्च रुद्रश्च साध्याश्च समरुद्गणाः आदित्यावसवो रुद्रा अश्विनौ च भिषग्वरौ अदितिर्देव माता च स्वाहा सिद्धिः सरस्वती कीर्तिर्लक्ष्मीर्धृतिश्चायासिनी वाली कुहोस्तता धनुश्च सुरसा चैव विनता भद्रुरेव च देवपुत्रश्चयाश्चोक्ता देवमातर एव च सर्वास्त्वामभिषिञ्चन्तु सुराश्चाप्सरसाङ्गणाः नक्षत्राणि मुहूर्ताश्च पक्षाहोरात्रसन्धयः संवत्सरादिदेशाश्च क्षणाः काष्ठाः कलालवाः सर्वे त्वामभिषिञ्चन्तु कालस्यावयवाः शुभाः ये चान्ये मुनयो देवा देवव्रतपरायणाः सशिष्यास्त्वामभिषिञ्चन्तु सदाचारास्तपोधनाः सप्तर्षयः सदाराश्च ध्रुवस्थानानि यानि च मरीचिरत्रिः पुलः पुलस्त्यः क्रतुरङ्गिराः भृगुः सनत्कुमारश्च सनकोऽथ सनन्दनः सनातनश्च दक्षश्च जैगीषव्यो भगन्धरः एकतश्च द्वितश्चैव त्रिकोजा बालिकाश्यपौ दुर्वासा दुर्विनीतश्च कण्वः कात्यायनस्तथा मार्कण्डेयो दीर्घतपाः शूरः विदोरथः पूर्वः संवर्तकश्चैव च्यवनोत्रिः पराशरः द्वैपायनो यभक्रेतो देवराजः सहानुजः पर्वतास्तरवो वल्यः पुण्यान्यायतनानि च प्रजापतिर्दितिश्चैव गावो विश्वस्य मातरः वाहनानि च दिव्यानि सर्वे लोकाश्चराचराः अग्नयः पितरस्ताराधीमूता अन्दिशो जलम् ये ते चान्ये च बहवः पुण्यसङ्कीर्तनाम् शुभैः लोयैस्त्वामभिषिञ्चन्तु सर्वभूतिविवृद्धये यथाभिषिक्तो मघवा एतैर्मुदितमानसैः अधुना जगद्गुरु स्वरूपानंद सरस्वती स्वामी करकमल संजातान् अविमुक्तेश्वरानंद सरस्वती स्वामिनः उत्तराम्नाय ज्योतिष्पीठे पट्टाभिषिक्तान् विदद्मः। सुरास्त्वामभिषिञ्चन्तु ये च सिद्धाः पुरातनाः ब्रह्मा विष्णुश्च रुद्रश्च साध्याश्च समरुद्गणाः आदित्यावसवो रुद्रा अश्विनौ च भिषग्वरौ अदितिर्देव माता च स्वाहा सिद्धिः सरस्वती कीर्तिर्लक्ष्मीर्धृतिश्चायासिनी वाली कुहोस्तथा धनुश्च सुरसा चैव विनता भद्रुरेव च देवपत्न्यश्च याश्चोक्ता देवमातर एव च सर्वास्त्वामभिषिञ्चन्तु सुराश्चाप्सरसाङ्गणाः नक्षत्राणि मुहूर्ताश्च पक्षाहोरात्रसन्धयः संवत्सरादिनेशाश्च क्षणाः काष्ठाः सर्वे त्वामभिषिञ्चन्तु कालस्यावयवाः